श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः शोकश्लोकत्वमागतः इत्यस्यां कारिकायाम् आदिकवेः आद्यश्लोकोऽपि शोक एव भवति इत्युक्त्वा सर्वत्र काव्ये रस एव आत्मभूतः इति दृष्टमस्माभिः। अयं विचारः स्पष्टतया ज्ञातः। इदानीम् अग्रिमकारिकां पश्यामः। सरस्वती स्वादु तदर्थवस्तु निष्यन्दमाना महतां कवीनाम् अलोकसामान्यमभिव्यनक्ति परिस्फुरन्तं प्रतिभाविशेषम्। अस्य श्लोकस्य अन्वयः एवमस्ति। स्वादु तदर्थवस्तु निष्यन्दमाना महतां कवीनां सरस्वती अलोकसामान्यं परिस्फुरन्तं प्रतिभाविशेषम् अभिव्यनक्ति। तदर्थवस्तु तदर्थवस्तु इत्यस्य अर्थ एव वस्तु, अर्थवस्तु। तत् अर्थवस्तु तदर्थवस्तु। अर्थवस्तु इत्यस्य वस्तुतत्वम् इत्यर्थः। अर्थशब्दस्य वस्तु इति शब्दान्तरमस्ति। वस्तुशब्दस्य च तत्वम् अर्थः भवति। पूर्वोक्तं यत् तदर्थवस्तु वस्त्वलङ्काररसेषु ध्वनिभेदेषु अर्थेषु वा रसरूपं मुख्यं तत्वं भवति। निष्यन्दमाना नि स्यदि शानच्च प्रत्ययः निष्यन्दमाना परिस्रवन्ति इत्यर्थः। महतां कवीनाम् अर्थात् महाकाव्यप्रणयनेन प्राप्तख्यातीनां कविश्रेष्ठानाम् इत्यर्थः। महाकवीनां सरस्वती सरसशब्दस्य अत्र ज्ञानसरः इत्यर्थः। सः वस्तुतः लक्ष्यार्थः भवति। यतोहि सरस्वती शब्दस्य सरः अस्य अस्तीति इत्यर्थः भवति। तत्र मतुप् ङीप्रत्ययः वाग्देवता इत्यर्थः भवति। ज्ञानसरः इति लक्ष्यार्थः अस्माभिः स्वीकरणीयः। अन्तर्वाहिनी नदी अपि सरस्वती भवति। कवीनां वाणी अपि अत्र यथा तेषां मनस्सु अन्तर्वाहिनीरूपेण वहति, तेषां वाणी अपि तादृशी वाणी अत्र परामृष्टा वर्तते सरस्वती शब्देन। अलोकसामान्यं लोकसामान्यं नाम अलौकिकमित्यर्थः। न लोकसामान्यम् अलोकसामान्यम् एवं भवति। परिस्फुरन्तं परि इति उपसर्गः। परिपूर्वकात् स्फुर धातुः सञ्चलने शत्रुप्रत्ययः। परिस्फुरन्तं नाम प्रतिभासमानं प्रतिभाविशेषम्। प्रतिभा नाम अपूर्ववस्तुनिर्माणक्षमा प्रज्ञा। तस्याः विशेषं प्रतिभाविशेषम्। प्रतिभाति इति प्रतिभा। काव्यात्मभूतं रसं प्रति भाति इति प्रतिभा इत्युच्यते। अपूर्ववस्तुनिर्माणक्षमा प्रज्ञा
प्रतिभा इति उक्तम्। अपूर्वतया नाम पूर्वस्य वस्तुनः निर्माणे क्षमा प्रज्ञा प्रतिभा, अथवा अपूर्वस्यैव वस्तुनः निर्माणे क्षमा प्रज्ञा इत्यपि वक्तुं शक्यते। प्रज्ञा नवनवोन्मेषशालिनी प्रतिभामता इत्यपि उक्तमस्ति। एवम् अपूर्ववस्तुनिर्माणक्षमा प्रज्ञा प्रतिभा तस्याः विशेषम्। रसावेशवैशद्यसौन्दर्यं काव्यं निर्मातुं समर्थाम्। अभिव्यनक्ति प्रकटं करोति, अभिव्यञ्जयति। अस्यां कारिकायाम् उपजातिवृत्तमस्ति। तस्य लक्षणमस्ति अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीया उपजातयस्ताः इति। तत्र वृत्तौ कारिकायाः विवरणम् एवं दत्तवान् आनन्दवर्धनः। तत्तु वस्तुतत्त्वं निष्यन्दमाना महतां कवीनां भारती अलोकसामान्यं प्रतिभाविशेषं परिस्फुरन्तम् अभिव्यनक्ति, येन अस्मिन् अतिविचित्रकविपरम्परावाहिनि संसारे कालिदासप्रभृतयः द्वित्राः पञ्चशा वा महाकवयः इति गण्यन्ते इति। तत् वस्तुतत्त्वं नाम अर्थवस्तु। वस्त्वलङ्काररसेषु प्रतीयमानेषु प्रकारेषु प्रधानीभूतं रसतत्त्वं। तत् निष्यन्दमाना प्रस्नुवाना का महतां कवीनां भारती। किं करोति सा? अलोकसामान्यं नाम अलौकिकं प्रतिभाविशेषं नवनवोन्मेषशालिनीं प्रज्ञां निस्यन्दमाना। अतिविचित्रकविपरम्परावाहिनी। कवीनां परम्परा अत्यन्तं विचित्रं भवति। तद्वति संसारे इत्यर्थः। अतिविचित्रकविपरम्परावाहिनी संसारे। वाल्मीकि व्यास कालिदासादयः द्वित्राः महाकवयः, द्वौ वा त्रयो वा। पञ्च वा षड् वा महाकवयः। वाल्मीकि व्यास कालिदास प्रवरसेन बाणभट्ट आनन्दवर्धन इत्यादयः सन्ति कवयः, महाकवयः गण्यन्ते, गणनाविषयी क्रियन्ते। अर्थवस्तु कारिकायां प्रतीयमानस्य कृते अर्थवस्तु इत्यस्य शब्दस्य प्रयोगः वर्तते। एतदर्थं वृत्तौ वस्तुतत्त्वम् इति लिखितमस्ति। तस्य अर्थः अत्र लोचनकारः अभिनवगुप्तः वदति यत् वस्तुपदम् अर्थ इत्यस्य तत्त्वं पदं वस्तु इत्यस्य विवृतिः इति। अर्थात् वस्त्वलङ्काररसात्मकेषु अर्थेषु वस्तुषु वा यद्वस्तु सारतत्वं तं निष्यन्दमाना कवीनां सरस्वती प्रतिभाविशेषम् अभिव्यनक्ति इति। लोचने तेन उक्तं वस्तुशब्देन अर्थशब्दं तत्त्वशब्देन च वस्तुशब्दं व्याचष्टे। अलोकसामान्यं प्रतिभाविशेषम् इत्यस्य अलौकिकं नवनवोन्मेषशालिनीं कारयित्रीं भावयित्रीं च उभयात्मिकां प्रज्ञां प्रकटयति काव्यनिर्माणचातुरीम् अधिकृत्य इति। एवं लोचने तेन लिखितमस्ति। पुनरेकवारम् अस्यां कारिकायां ये शब्दाः प्रयुक्ताः
तेषां विषये किञ्चिदवलोकनं कुर्मः। तच्च वयम् अग्रिमपाठे पश्यामः।